ओम आदाशक्तिये नमः। ओम अनन्तात्माय नमः। ओम अनन्ताय नमः। ओम काम धर्माय नमः। ओम काम न्यायाय नमः। ओम काम वैराग्याय नमः। ओम काम विश्वाय नमः। ओम काम अधर्माय नमः। ओम अज्ञानाय नमः। ओम वैराग्याय नमः। ओम मनीश्वराय नमः। ओम राजसाय नमः। ओम तामसाय नमः। ओम सात्विकाय नमः। ओम कंडकेभ्यो नमः। ओम दिवेभ्यो नमः। ओम कैशेभ्यो नमः। ओम कन्निकाय नमः। बीजेभ्यो नमः। पद्माय नमः। दीर्घाय नमः। कवर्णिने नमः। क्रोधाय नमः। कामय नमः। श्रद्धाय नमः। अनकाय नमः। ओम भैरवासाय नमः। ओम महेशाय नमः। ओम शंभवे नमः। ओम विनायकाय नमः। ओम शशिराय नमः। ओम वामदेवाय नमः। ओम गुरुवाक्षाय नमः। ओम कवर्द्रे नमः। ओम कामारे नमः। ओम अंधकासुराय नमः। ओम कंखाद्राय नमः। ओम गणाराक्षाय नमः। ओम कालकालाय नमः। ओम कृपांजे नमः। ओम भीमाय नमः। ओम प्रशस्ताय नमः। ओम मृगवाणिने नमः। ओम जटाधराय नमः। ओम कैलासवासिने नमः। ओम कौशिने नमः। ओम कठोराय नमः। ओम त्रिपुरान्तकाय नमः। ओम शाङ्काय नमः। बलवारुणाय नमः। अस्मद्दुर्गाय नमः। सामप्रियाय नमः। सूर्याय नमः। श्रीमूर्ति नमः। महाभैरवदेवताभ्यो पादारविन्दाभिष्टोत्रम् उपासన भुजां शिवे ज्ञानशून्यो भवन्तु समस्त समग्रान् अयं धर्मशंसि भैरव पादारविन्दार्पणमस्तु। घ्राव्यामि। अमृता विधानमधे। ओम श्रमपाय दशराय जमायते गौराय संराज्य वासोवे निदरे देवत्वा मेधानेवेषु वन्दे एतावन्धो वै देवानां सभां त एवास्मै सभां प्रेक्षन्ते तेन नमस्वन्ते आध्याय देवसुराक्षापतिभैरवद्विदात्म आनन्दतत्पूर्णीराजं सजामि।